नमस्कारः। ई पाठशालायां अस्यां भवतः हार्दिकं स्वागतम्। इदानीं सूर्यसिद्धान्तः इति विषयं किञ्चित् पठामः। तत्र पञ्चमं प्रश्नपत्रं ग्रहाणां गतयः इति तृतीयपाठः एतस्य नाम। इदानीं सूर्यसिद्धान्तस्य पठनं किमर्थम् आवश्यकं तदुद्देश्यानि। अस्य ग्रन्थस्याध्ययनेन भवान् खगोलीयपिण्डानां गतिविषयकज्ञाने निपुणो भविष्यति। गतिविषयकप्राचीन अर्वाचीनसिद्धान्तयोः तुलनात्मकाध्ययने प्रवृत्तो भविष्यति। ग्रहस्पष्टीकरणस्य पूर्वपीठिकायाः ज्ञाने दक्षो भविष्यति। सूर्यसिद्धान्तस्य विभिन्नानां गणितविषयाणां परिज्ञाने दक्षो भविष्यति। इदानीम् एतस्य परिचयः। आकाशस्य विभिन्नग्रहनक्षत्रादिखगोलीयपिण्डानां गतिस्थित्यादीनाम् अध्ययनं ज्योतिषशास्त्रमाध्यमेन क्रियते। शास्त्रेस्मिन् गतेः विशिष्टमहत्त्वं वर्तते, यतोहि प्राचीनपरम्परायां गत्याधारेण एव खगोलीयपिण्डानां विभागः आचार्यैः विहितः। यथा गच्छतीति ग्रहः इति व्युत्पत्त्या ग्रहाः गतिमन्तः तथा च न क्षरति चलति तन्नक्षत्रम्, एवं स्वगतेः अभावात् एवंविधानां पिण्डानां नक्षत्रसंज्ञा भवति। अनेकैः आचार्यैः ग्रहपरिभाषाप्रसङ्गे गतिमवलम्ब्य स्वस्वमतानि प्रतिपादितानि। सैद्धान्तिकदृष्ट्या गतिमतां ग्रहाणां खगोलीयप्रमापकाः क्रान्त्यंशविषुवांशाः गतिवशात् परिवर्तमानाः, परञ्च नक्षत्राणां स्थिरत्वात् क्रान्त्यंशविषुवांशाः स्थिरा एव। नित्यप्रति आकाशस्य अवलोकनेन ज्ञायते यत् समेषां खगोलीयपिण्डानां प्रत्यगमनं भवति, तर्हि कथमाचार्यैः नक्षत्राणाम् अचलत्वं स्वीकृतं? भवतु, वस्तुतस्तु सम्पूर्णभचक्रस्य एव प्रवहवायुवशात् प्रत्यगमनं भवति। न तु नक्षत्राणि स्वगत्या प्रचलन्ति, ग्रहाणां गतिः विद्यते। अतः शीघ्रगतिकग्रहचन्द्रस्य रात्रिद्वयावलोकनेन एव प्रवहवायोः विपरीतदिशि गमनम् अर्थात् स्वकीयगत्या प्राग्गतित्वं प्रत्यक्षतया सिद्धं भवति। ग्रहाणां दर्शनेन परिज्ञायते यत् एतेषां गतिरपि तुल्या न वर्तते। चन्द्र बुध शुक्राणां प्राग्गमनम् अतिशीघ्रगत्या भवति, गुरुशन्योः च महता कालेन जायते। यद्यपि शास्त्रकारैः ग्रहाणां योजनात्मिका गतिः तुल्यैव प्रतिपादिता, परन्तु कक्षाभेदात् तेषां कोणात्मकगतयः भिन्नाः भवन्ति। यतः कोणात्मकमानेन महद्योजनात्मकवृत्ते एकस्मिन् योजने यावत्यः कलाः न तावत्यः कलाः स्वल्पयोजनात्मवृत्तौ भवन्ति। अतः सर्वेषां ग्रहाणां योजनात्मकगतिमाने तुल्येऽपि भूगर्भाभिप्रायिक ऊर्ध्वोर्ध्वस्थापनात् कैक्षिकमानम् अतुल्यत्वात् अनुपातलब्धाः कलात्मकगतयः भिन्नाः भवन्ति। अतः येषां योजनात्मककक्षामानं स्वल्पं भवति ते शीघ्रगतिकाः ग्रहाः, तथा च येषां योजनात्मककक्षामानं महद्भवति ते मन्दगतिकाः ग्रहाः भवन्ति। एवं प्रकारेण भचक्रगताः ग्रहाः स्वस्वमार्गगतिकाः भ्रमन्ति। एते एव ग्रहाः यदा कदा विपरीतदिशि भ्रमन्ति, तादृशाः यदि एवम् अवलोक्यन्ते दृश्यन्ते, अनेन तेषां वक्रगतित्वं सिद्ध्यति। भारतीयवाङ्मयस्य अनुशीलनेन ज्ञायते यत् अतिप्राचीनकालादेव वक्रगतिकविषयकज्ञानम् अस्माकम् आचार्याणां पार्श्वे आसीत्। महाभारतेऽपि वक्रगतिकग्रहाणां वर्णनं प्राप्यते। इमे गतयः ग्रहसम्बद्धाः आधारीकृत्य ग्रन्थेऽस्मिन् सूर्यसिद्धान्ते ग्रहाणां वक्रातिवक्रा कुटिला मन्दा मन्दतरा समा शीघ्राः इति प्रतिपादिताः सन्ति। तत्रापि मुख्यत्वेन वक्रा विकलमन्दा शीघ्रसमाः पञ्चैव गतयः
परिगणिताः। आधुनिकैः विद्वद्भिः अत्याधुनिक यंत्रोपकरण साहाय्येन दृष्टं यत् नक्षत्राणामपि स्वकीया गतिर्भवति, परन्तु नक्षत्राणाम् अतिदूरत्वात् सामान्य रूपेण नग्नचक्षुषा गतेः प्रतीतिर्न जायते, अतः एतेषां नक्षत्रत्वं युक्तियुक्तम्। एवमेव ग्रहाणां गतिविषयेपि प्राचीन अर्वाचीनमतयोः संवादः दृश्यते। आधुनिकपक्षे वास्तविकरूपेण तु ग्रहाः दीर्घवृत्ताकारकक्षायां भ्रमन्ति, न तु वृत्तात्मककक्षायाम्। अतः अतिदूरत्वात् स्थानविशेषे ग्रहस्य वक्रगतेः प्रतीतिरेव जायते। स्वयं ग्रह कदापि वक्रगतिको न भवति। एवं वक्रगतेः सत्तायाः निरासः कृतः आधुनिकैः। प्राचीनमते प्रत्यक्षप्रमाणं प्रबलप्रमाणं भवति, अतः वक्रगतिकग्रहस्य प्रत्यक्षदर्शनात् आचार्यैः वक्रगतेः सत्तापि स्वीकृता। अमुमेव आशयम् अङ्गीकृत्य ग्रहाणां विविधगतयः शास्त्रकारैः अभिमता। इदानीं ग्रहगतिसम्बद्धाः केचन पारिभाषिकशब्दाः। सर्वप्रथमं नक्षत्रं, नक्षरति इति नक्षत्रम्, अर्थात् यस्य स्वकीया गतिः न भवति तन्नाम नक्षत्रम्। आधुनिकमतानुसारं स्वप्रकाशेन प्रकाशितं पिण्डं नक्षत्रं भवति। द्वितीयं ग्रह, गच्छति इति ग्रहः, अर्थात् यस्य स्वकीया गतिः भवति सः ग्रहः। आधुनिकदृष्ट्या सौरमण्डलीयग्रहाणां सन्दर्भे यानि पिण्डानि सूर्यं परितः भ्रमन्ति तथा च सूर्यप्रकाशेन प्रकाशितानि भवन्ति तानि ग्रहसंज्ञानि। तृतीयं भगणः, षट्युत्तरत्रिंशदंशात्मकः द्वादशराशीनां समूहः भगणः। प्रवहः, प्रवहः नाम वायुविशेषः, य नियतगत्या पश्चिमाभिमुखं भवति सहैव स्ववेगेन सग्रहचक्रमपि चालयति। योजनं, प्राचीनकाले दूरत्वमापनार्थं प्रयुक्तं मापविशेषं, यथा स्याद्योजनं क्रोशचतुष्टयेन, अर्थात् चतुष्कोशात्मकं यद्मानं एकयोजनात्मकं परिगण्यते। इदानीम् उच्चं, ग्रहभ्रमणमार्गस्य केन्द्रस्थानात् दूरतमः बिन्दुः उच्चपदेन ज्ञायते। समा, ग्रहस्य मध्यमगतितुल्या गतिः समा भवति। शीघ्रतरा, ग्रहस्य मध्यमगतेः अधिका वर्धमाना च गतिः शीघ्रतरा भवति। शीघ्रा, खेटस्य मध्यमगतेः अधिका क्षीयमाना च या गतिः सा शीघ्रा भवति। मन्दतरा, खचरस्य मध्यगतेः अल्पा क्षीयमाना च गतिः मन्दतरा भवति। मन्दा, ग्रहस्य मध्यमगतेः अल्पा वर्धिष्यमाणा च सा गतिः मन्दा। विकला, यदा ग्रहः मार्गीं गतिं त्यक्त्वा वक्रगतिकः भवति तयोर्मध्ये यदा गतेरभावः सा एव विकलाख्या। अतिवक्रा, यदा ग्रहाः मार्गीं गतिं त्यक्त्वा विपरीतादिगमनं कुर्वन्ति सा अतिवक्रा। वक्रा, यदा ग्रहाः मार्गगतिं हित्वा क्षीयमाणां गत्यां विपरीतदिग्गमनं कुर्वन्ति सा वक्रा गतिः भवति। इदानीं गतिविषयकं वृत्तचित्रं दत्तम्, एतस्य प्रतिपादनं कुर्मः। एतत् चित्रं दृष्ट्वा एतस्य गतिसिद्धान्तस्य अष्टधागतेः सिद्धान्तस्य स्पष्टता भवति। गतिसम्बद्धः अयं मूलश्लोकः शास्त्रात् गृहीतः। सः पश्चाद् व्रजन्तोतिजवान् नक्षत्रैः सततं ग्रहाः जीयमानास्तु लम्बन्ते तुल्यमेव स्वमार्गगाः। प्राग्गतित्वमतस्तेषां भगणैः प्रत्यहङ्गतिः परिणाहवशाद् भिन्ना तद्वशाद् भानि भुञ्जते। अयं च गतिसम्बद्धः श्लोकः। अस्य सरलार्थः इदं भचक्रं सखेटं भ्रमं दृश्यते। तत्र
ब्रह्मणा सृष्ट्यारंभे सृष्ट्वा अश्वन्यादौ स्थापितं भचक्रमेतत् यत्र स्थापितं तत्र नित्यं नियतगत्या प्रवहमान प्रवहनामकवायुः प्रवहति प्रवहानिलस्य अतिजवेन अत्यन्तवेगेन समाहतं भचक्रं सग्रहं पश्चिमाभिमुखं भ्रमणे प्रवृत्तम् अतः प्रवहवायुवशात् ग्रहाणामपि प्रत्यग्गतिः भवति अस्याः प्रवहवायोः अतिशीघ्रागतिः भवति अतः एकाहोरात्रेण भवृत्तस्य परिभ्रमणं जायते तया शीघ्रगत्या नक्षत्रैः सह पश्चिमाभिमुखं गच्छन्तः ग्रहाः स्वस्वकक्षासु नक्षत्रापेक्षया पूर्वदिशि लम्बायमाना भवन्ति यथा एकस्मिन् दिवसे प्रातःकाले कोऽपि ग्रहः येन नक्षत्रेण सह उदेति स एव ग्रहः द्वितीये प्रातःकाले तस्य नक्षत्रस्य उदयानन्तरम् उदेति अर्थात् तन्नक्षत्रात् पूर्वदिशि लम्बितः दृश्यते अनेन ग्रहाणां पूर्वाभिमुखगतिः सिध्यति ग्रहाणामियं पूर्वाभिमुखागतिः स्वस्वकक्षानुरोधात् ग्रहाणां भगणानुपातेन सिद्धा कलात्मिका दिवसात्मिका गतिः असमाना भवति अनयैव गत्या ग्रहाः राशीनां भोगं कुर्वन्ति अतः एतद्विषयकं यदि उपपत्तिं पश्यामः तर्हि प्राचीनसिद्धान्तानुसारं सर्वे ग्रहाः स्वस्वकक्षासु भ्रमन्ति यासां कक्षाणां केन्द्रे भूकेन्द्रं वर्तते यद्यपि सर्वेषां ग्रहाणां योजनात्मिका गतिस्तु तुल्या एव भवति परञ्च तेषां कक्षाणाम् ऊर्ध्वाधस्संस्थितिवशात् योजनात्मकं मानं भिन्नं भवति अतः कक्षाणाम् अतुल्यत्वात् कलात्मकगतयः भिन्नाः स्यादेव यतोहि दीर्घाकारवृत्ते एकस्मिन् योजने यावत्यः कलाः लघ्वाकारके वृत्ते न तावत्यः कलाः भवन्ति क्षेत्रेस्मिन् अधः प्रदत्तमस्ति अत्र लघुकैक्षिकमहत्कैक्षिकग्रहौ तुल्ययोजनात्मिकगतिकौ स्तः द्वौ एव एकयोजनं व्रजतः तुल्ययोजनात्मकगतिभूते सत्यपि कोणीयगतिः भिन्ना भिन्ना भवति अनेन क्षेत्रेण एतत् स्पष्टं भवति तत्सम्बद्धः अयं सिद्धान्तः ग्रन्थात् गृहीतः अदृश्यरूपाः कालस्य मूर्तयो भगणाश्रिताः शीघ्रमन्दोच्चपाताख्या ग्रहाणां गतिहेतवः तद्वातरश्मिभिर्बद्धास्तैसव्येतरपाणिभिः प्राक्पश्चादपकृष्यन्ते यथासन्नं स्वदिङ्मुखम् प्रवहाख्यो मरुत्तांस्तु सोच्चाभिमुखमीरयेत् पूर्वापरापकृष्टास्ते गतिञ्यान्ति पृथग्विधाम् वक्रातिवक्रा कुटिला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणामष्टधा गतिः तत्रातिशीघ्रा शीघ्राख्या मन्दा मन्दतरा समा ऋज्वीति पञ्चधा ज्ञेया या वक्रा सातिवक्रगा अस्य सामान्यार्थः इदानीं श्रोतव्यः सामान्येन ग्रहाणां मध्यगति विषयज्ञानस्य निरूपणं ग्रन्थेषु यथा कृतमस्ति तथा एतस्यापि अभिज्ञानं कर्तव्यं वस्तुतः एते ग्रहाः अष्टविधाः गच्छन्ति इति शास्त्रीयसिद्धान्तः किन्तु प्रात्यक्षिकरूपेण ग्रहाणाम् अष्टविधा गतिर्न भवति सा तु एकाकी एव एका गतिः किन्तु भेदात् अष्टविधाः गतयः शास्त्रेषु दृश्यन्ते वर्णिताश्च सन्ति यथा तथा यथा पूर्वोक्तं तथैव इदानीं ग्रहाः स्वकीयां स्वकीयां गतिं स्वस्वभ्रमणमार्गेण पूर्वप्रतिपादितमध्यगत्या भ्रमन्ति अनया मध्यगत्या साधितग्रहस्पष्टग्रहयोर्मध्ये प्रत्यक्षान्तरं नभसि दृश्यते अनेन ज्ञायते यत् ग्रहाणां मध्यातिरिक्ता काचिद् अन्या विशिष्टा गतिरपि भवति अस्याः एव गतिविषये अत्र गदितं यत् शीघ्रोच्चमन्दोच्चपात एव अस्याः हेतवः भवन्ति अर्थात् मध्यगत्या भ्रमन्तः ग्रहाः
भगण निबद्ध शीघ्रमंदोच्चपात निजाकर्षण शक्तिया स्वाभिमुखम आकृष्यन्ते। एते शीघ्रोच्च मंदोच्चपाताः अदृश्य रूपाः भवन्ति, अर्थात ग्रह नक्षत्र सदृशं भौतिक पिंडात्मकं स्वरूपं न भवति यस्य दर्शनं स्यात्। एतेपि अत्यंत मंदगत्या भ्राम्यमाणाः महता कालेन स्वभगणं पूरयन्ति। भौतिक सत्ताया अभावेपि एते शीघ्र मंदोच्चपाताः स्वकीय वातात्मक शक्त्या ग्रहान् स्वाभिमुखम् आकृष्यन्ते, येन मध्यगत्या भ्रमन् ग्रहस्य मध्यमगतौ वैलक्षण्यम् उत्पद्यते। तथा च ग्रह कदाचित् पूर्वदिशि कदाचित् च पश्चिमदिशि भ्रमति। प्रवहनामकवायुः अपि सर्वान् सूर्यादिग्रहान् स्वस्वोच्चं प्रति प्रेरयति। एतस्मात् कारणात् शीघ्रमन्दोच्चपातजन्याकर्षणवशात् सकलाः खेचराः पूर्वपश्चिमदिशि अपकृष्टास्सन्तः मध्यमगतेः भिन्नाम् अनियतां प्रतिपलविलक्षणां गतिम् आप्नुवन्ति। एवं प्रकारेण वैलक्षण्यत्वात् ग्रहाणाम् अष्टविधगतयः जायन्ते। ताः वक्रातिवक्रा विकला मन्दा मन्दतरा समा शीघ्रात् शीघ्रतराः सन्ति। तत्र मध्यमगतितुल्या समा समागतेः अधिका उपचीयमाना गतिश्शीघ्रतरा, तथा च समगते अल्पा किन्तु वर्धिष्यमाणा गतिः मन्दा, समागते अल्पा क्षीयमाणा च गतिः मन्दतरा भवति। क्षीयमाणा गतिरियं यदा शून्या भवति, अर्थात् ग्रहगते अभावः परिलक्षते, सा विकलाख्या। अस्मादेव स्थानात् वक्रगतिः आरभ्यते। स्थानादस्मादारभ्य सामान्य गमनात् भिन्न दिशि अपचीयमाना गतिः वक्रा तथा च वर्धिष्यमाणा अतिवक्रा भवति। एतासु अष्टविधगतिष्वपि मन्दा मन्दतरा शीघ्रा शीघ्रतरा समाः एताः पञ्चगतयः मार्गीगतयः भवन्ति, तथा च वक्रातिवक्रे वक्रगती भवतः। विकलायां गतेरभावात् सा न मार्गी न च वक्रा। तत्रापि मन्दे मन्दतरायाः शीघ्रे अतिशीघ्रायाः वक्रे च अतिवक्रायाः अन्तर्भावात् गतेः पञ्चभेदाः। अत्रापि विकलायां गतेः शून्यत्वात् मार्गी वक्री चेति गतेः द्वावेव भेदौ वर्तेते। अत्र विशेषः किञ्चित् ध्यातव्यः विषयः विद्यते। स च प्रवाहवायुवेगेन ग्रहाणां स्वोच्चं प्रति गमनप्रसङ्गे आचार्य रंगनाथेन स्वकीयं विशिष्टं मतं उपस्थापितं। तैः ग्रहोच्च विषये कथितं यत् प्रवाहवायुभ्रमणेन ग्रहाणां यदुच्चम् अर्थात् तेषां यस्यां दिशि उच्चता तदेव तेषां उच्चं, तच्च पूर्वदिगेव, अतः प्रवाहवायुः ग्रहान् पूर्वदिक्सम्मुखं प्रेरयति। अयं पक्षः विचारणीयः। आधुनिकविज्ञानानुसारेण ग्रहभ्रमण प्रसंगे वक्रगतिः कदापि न संभवति। ते सर्वदैव एकस्यां दिशि भ्रमन्ति, परञ्च सतताकाशदर्शनेन वक्रगतिकाः ग्रहाः दृश्यन्ते। तर्हि कथमेषा वक्रगतिः उत्पद्यते? सौरमण्डलस्य वर्तमानस्वरूपानुसारं वक्रगतेः प्रतीतिः संभवति। यतोहि भूमिः सूर्यं परितः भ्रमति, तथा च सूर्यः सर्वेषां ग्रहाणां दीर्घवृत्ताकारकक्षाणाम् एकस्यां नाभौ तिष्ठति। प्राचीनखगोलवैज्ञानिकेन कोपर्निकस् नामकेन स्वकीयग्रन्थे तथ्यमिदं प्रदर्शितम्। अतः भूमेः चलत्वं स्वीकर्तव्यम्। एवं कृते सति ग्रहाणां वक्रादिविलक्षणगतीनां ज्ञानं सहजतया भवितुं शक्यते। यदि भूः अचला सर्वेषां केन्द्रे च स्वीकृता, तर्हि कथमपि वक्रगतेः दर्शनं भवितुं न शक्यते। अस्माकम् आचार्यैः तु भूमेः अचलत्वमेव प्रतिपादितं। सर्वेषां केन्द्रेऽपि भूः एव अभिमता। स्थितावस्यां वास्तविकरूपेण गतेः वक्रत्वं कथमपि न प्रतीयते। आचार्यैरपि अष्टविधगतयः एव प्रोक्ताः। एताः गतयः कथं ग्रहेषु उत्पद्यन्ते इति शास्त्रे कुत्रापि नोपलभ्यते। अनेन संभाव्यते यत् कदाचित् प्राचीनाचार्या अपि भूमेः चलत्वं सूर्यकेन्द्रिकत्वं च जानन्ति स्म। उदाहरणार्थं
इयं सारिणी द्रष्टव्या। अत्र दिनाङ्कपुरस्सरं गुरोः वक्रगतेः प्रदर्शनं कृतमस्ति। यथा एतत् सारिणीं दृष्ट्वा भवतां कृते सम्यक् अधिष्ठानं भवति। इदानीम् अग्रेपि गुरोः स्पष्टमानं प्रतिदिनम् अपचीयते, अनेन अस्य वक्रत्वं सिद्धम्। अनेन सम्भाव्यते यत् कदाचित् प्राचीनाचार्य अपि भूमेः चलत्वं सूर्यकेन्द्रिकत्वं च जानन्ति स्म। इदानीम् उदाहरणार्थम् अग्रे किञ्चित् वक्ष्यामः, किन्तु ततः पूर्वं ग्रहाणां पूर्वाभिमुखी गतिविषये पश्चिमाभिमुखी गतिविषये अस्माकमाचार्यैः यत् प्रतिपादितमस्ति तस्य एकवारं पुनः स्मरणं कुर्मः। वस्तुतः आचार्याणां यन्मतं विद्यते यद् ग्रहाः अस्माकं पश्चिमाभिमुखं प्रतिदिवसम् अहर्निशं गच्छन्ति इति वयं प्रातः सायं पश्यामः, किन्तु ग्रहाणां स्वकीया या गतिर्विद्यते सा तु पूर्वाभिमुखी। उद्धरणार्थं कुलालचक्रस्य उद्धरणे कश्चन कीटः कुलालचक्रस्य विपरीताङ्गतौ भ्रमति, कुलालचक्रस्तु तद्विपरीतगतिं भ्रमति। तथैव ग्रहाः स्वकीयया गत्या पश्चिमात् पूर्वाभिमुखं व्रजन्ति। एतत् भचक्रं सम्पूर्णं पूर्वदिक्तः पश्चिमदिशं प्रति गच्छति इति वयं पश्यामः। इदानीं ग्रहाणां वक्रगतित्वे क हेतुः इत्यपि तैः कारणरूपेण उक्तमस्ति। तत्र ग्रहाणां वक्रगतित्वे पाताः मन्द उच्चाः ग्रहाणां वक्रगतित्वे हेतुरूपेण स्वीकृताः। वस्तुतः उदाहरणार्थं यदि वयम् एकम् उदाहरणं पश्यामः तर्हि अत्र इयं सारिणी प्रदत्ता अस्ति। क्रमशः एकस्मिन् पक्षे दिनाङ्काः प्रदत्ताः, द्वितीयपक्षे गुरोः वक्रगतेः प्रदर्शनं कृतम्। एकविंशतिदिनाङ्कस्य मार्चमासस्य 15-2000 एतत् प्रदर्शनं विद्यते। तस्मिन् दिवसे गुरुः त्रिराशौ 22 20 12 माने प्रदर्शितः। पुनश्च तस्मिन्नेव मासे अपरे दिवसे 22 स एव गुरुः शनैः शनैः हीनतां याति। अर्थात् तत्र राशि अंशमानं समानमेव, किन्तु कलामानं विंशतितः क्षीयमानः दृश्यते। तत्र 16 प्रदर्शितं, विकलात्मके माने च 50 प्रदर्शिताः। अनेन गुरोः क्षीयमानत्वं स्पष्टं भवति। पुनश्च तृतीये दिवसे 23 दिनाङ्के स एव गुरुः कलात्मके माने 13 विकलात्मके माने च 5 इति प्रदर्शितः। अनेन पुनः इतोपि अग्रे तस्य वक्रगतित्वं सिद्ध्यति। तत् इतोपि प्रबलीकरणाय 24 कलात्मके माने 10 विकलात्मके माने च 7 इति प्रदर्शितम्। अनेन पुनः तस्य क्षीयमानत्वं सिद्ध्यति। अग्रे च 25 कलास्थाने 6 विकलास्थाने च 45 प्रदर्शिताः। अनया सरण्या नितरां स्पष्टं भवति यत् 21 25 गुरोः वक्रगतित्वं सिद्ध्यति। तच्च सः गुरुः कलात्मकेन मानेन 20 आरभ्य प्रतिगच्छति 6 कलापर्यन्तम्। अतः एषः उपक्रमः ग्रहाणां वक्रगतित्वदर्शनाय सुतरां योग्यः।
अनेन प्रकारेण सूर्य सिद्धांत अध्येतॄणां कृते ग्रहाणां गतित्व विषये वक्र गतित्व विषये च स्पष्टता भवति। भवतु इदानीं अन्येपि विषयाः केचन सन्ति ग्रहाणां गतित्व वक्र गतित्व स्पष्टीकरणाय, तेपि यथासमयं व्याख्यास्यामः। इदानीं दूरस्थितो स्व शीघ्रोच्चात् ग्रह शिथिल रश्मिभिः इति एकम् उद्धरणं विद्यते। अनेन ग्रहाणां वक्रगतित्वं शीघ्रोच्चात् पातात् मन्दोच्चात् च तेषां गतित्वे भेदाः उत्पद्यन्ते। सूर्यसिद्धान्तेपि एतस्मिन् विषये बहुधा कथितमस्ति। सिद्धान्तशिरोमणौ भास्कराचार्योऽपि ग्रहाणां वक्रगतित्वे हेतूनां प्रदर्शनं कृतवान्। तथैव अन्येऽप्याचार्याः आर्यभटप्रभृतयः तेषां विषये कथितवन्तः। एवं रीत्या अत्र ग्रहाणां गतित्वे वक्रगतित्वे च हेतूनां विषये भवान् ज्ञातवान्। पुनः अस्यैव पाठस्य अध्ययनेन यद्भवता ज्ञातमस्ति तस्य सारांशरूपेण पुनः स्मारणम्। ज्योतिषशास्त्रे गतेः अत्यन्तमहत्त्वपूर्णा भूमिका वर्तते। गत्याधारेणैव ग्रहनक्षत्रादीनां विभागः जातः इति भवान् ज्ञातवान्। पुनश्च प्रवहवायुः प्रवहो प्रवहाख्यो मरुत्तांस्तु स्वोच्चाभिमुखमीरयेत् पूर्वापरापकृष्टास्ते गतिं यान्ति पृथग्विधाम् इति सूर्यसिद्धान्ते लिखितम्। एषः ग्रहगतित्वे वक्रत्वे हेतुरूपेण स्वीकृतः। प्रवहवायुः सखेचरान् सकलभचक्रं पश्चिमाभिमुखं भ्रामयति, एषा ग्रहाणां वास्तविकगतिः न भवति। ग्रहाणां स्वाभाविका मध्यमा गतिः पूर्वाभिमुखा गतिर्भवति। सौरसिद्धान्तानुसारेण ग्रहाणाम् अष्टविधगतयः पठिताः, तत्रापि मूलत्वेन मार्गी वक्री गती भवतः। शीघ्रमन्दोच्च पाताः ग्रहाणां मध्यमगतौ वैलक्षण्यं वैकल्यं च उत्पादयन्ति। एतेषामपि अत्यन्तल्पा गतिः भवति। प्रवहवायुरपि ग्रहान् उच्चं प्रति प्रक्षिपति इति भवान् अस्य अध्ययनेन ज्ञातवान्। अष्टविधगतिषु वक्रागतिरपि भवति। अस्याः प्रतीतिस्तु भवति, परञ्च आधुनिकविज्ञानानुसारेण ग्रहाणां वक्रगतिः कदापि न भवति, स तु एकदिशि सदा एकदिशि एव भ्रमन्ति इति आधुनिकविज्ञानेन स्वीक्रियते। अतः अस्माकं सूर्यसिद्धान्तस्य यः सिद्धान्तः विद्यते ग्रहाणां वक्रगतित्वे हेतुविषये, सः सिद्धान्तः वस्तुतः भूमेः केन्द्ररूपेण स्वीकरणे सति एव विद्यते। अन्यैः आधुनिकैः भूमिः केन्द्रत्वेन न स्वीक्रियते, सूर्यः स्थिरः मन्यते, अतः तत्र वक्रगतित्वहेतुः नास्ति इति कारणम्। इदानीम् आशा अस्ति यद्भवान् ग्रहाणां वक्रगतित्वविषये गतिविषये च सम्यक्तया ज्ञातवान् स्यात् इति शुभकामनाः।